श्रीमन्नारायणीयं दशकम् 53 धेनुकासुरवधः धेनुकासुरवधम् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तता गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रा परित्राणकृतेव तेन तदेव देवारभतास्तदाय कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसखस्य वाचा मोदादगाधेनुककाननं त्वम् उत्तालतालीनिव हेत्वदुक्त्या बलेन दूतेत बलेन दोर्भ्यां मृदुः करश्चाभ्यपतत् पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो दैनुकपालनेऽहं कथं वदं दैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीगणस्त्वं तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरास्तस्थालेषु केलन् भगवन् निरास्तः विनिघ्नति त्वय्यत जम्बुकौगं सनामकत्वात् वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धम्प्यदितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वं सत्यं फलं जातमिहेतिहासे बालैः समं तालफलान्यभुङ्क्ताः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान् यदद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।